ब्रह्मणो वेदामृतेनावतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं मृगां वधून् वागधेयैनैवैनं प्रणयते ब्राह्मणा ऋषयोद्धरेत ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवता निरुद्धरते यावतीर्वै देवतास्ताः सर्वा वेदविधिब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवे दिवे नमस्कुर्यान्न श्रीलिङ्गेऽर्तये देवता एव देवता प्रीणाते पर्याप्त्यानन्तराय सर्वेष्टवादरात्रवत्तममहर्भवति सर्वच्चाप्यै सर्वत्यजत्यै सर्वमेव तेनाप्नोति सर्वं जयते वृषशैलाधिपतनैव दैवतन्नः वृषभाधीश्वरैव दैवतन्नः फणशैलाधिपदैव दैवतन्नः भगवान् वेङ्कटदैव दैवतन्नः श्रीनिवासः परदैवतन्नः श्रीनिवासः परमन्नतन्नः श्रीनिवासः कुलदैवतन्नः श्रीनिवासः परमान्नतन्नः अत्राज्ञैः भाग्यलक्ष्मीः करतलकमले सर्वदा धान्यलक्ष्मीः दोर्दण्डे वीरलक्ष्मी उदयवर्षिते भौतकारण्यलक्ष्मीः खट्वाङ्गे सौर्यलक्ष्मीः निखिलगणाण्डम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौर्यलक्ष्मीः वेदविजेतां सर्वसाम्राज्यलक्ष्मीः राज्यं शोभनात्मं मय्यते धान्यं धनं दशं बहुपुत्रलाभो शतसंवत्सरम् सर्वमेव देवात् सर्वं जयते